युगप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शुभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनमितां प्रणमामि सदा उमां बिन्दस्थां बिन्धनिलयां दिव्यस्थाननिवासिनीं योगिनीं युगमातां च चण्डिकां प्रणमाम्यहम् ईशानो मातरं देवीमीश्वरीमीश्वरप्रियां प्रणोतस्मि सदा दुर्गां संसारार्णवतारिणीं यो ईदं पठति स्तोत्रं शृणुयाद् वापि यो नरः सोमुक्तः सर्वपापेभ्यो मुदते दुर्गया सह इति कुब्जिकास्तन्त्रे दुर्गास्तोत्रं समावृतम्। ॐ